भगवद्गीते अध्याय हदि श्रद्धात्रयो भागयोग वसुदेवसुतं देवं कंसचाणोरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं श्रीकृष्णो वन्दे जगद्गुरुं ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ सप्तदशोऽध्यायः अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषा निष्टातुका कृष्ण सत्वमाहो रजस्तमः श्री भगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा सात्विकी राजसी छैव तामसी चेतितां सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः यजन्ते सात्विकादेवान् यक्ष रक्षांसि राजसाः प्रेतान्भूतगणांश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरन् तप्यन्ते एतपो जनाः दम्भाहङ्कारसंयुक्ताक् कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तशरीरस्थन् तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथादानन् तेषां भेदमिमं शृणु आयुःसत्त्वबलारोग्य सुखप्रीतिविवर्धनाः प्रस्यास्निग्धा स्थिरारुद्या आहारा सात्विकप्रियाः कट्वं ललवणात्युष्ण आहाराराजसस्येष्टा दुःखशोकामयप्रदाः यातयामङ्ग्रतकतरसं पूतिपर्युषितञ्च यत् उच्छिष्टमपि चामैर्ध्यं भोजनन्तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टोयुज्यते यष्टं व्यमेवेति मनस् समाधाय स सात्विकः अभिसंधायतु या तो फलं संभार था मापे चाहिए भाई इस भरत श्रेष्ठा तय एक्न्यों विद्धि नमः सुर्था नम्‍म मंत्रही नमः दक्षिनम्‍म श्रद्धा विरहीता एक्न्यं तामसम्‍परिचक्षते देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरन्तप उच्यते अनुद्वेगकरौ वाक्यं सत्यं प्रियहितञ्च यत् स्वाध्यायाभ्यसनञ्च वाङ्मयं तप उच्यते

तत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसैञ्चलमध्रुवम् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतम् पातव्यमिति यद्दानं दीयते नुपकारिणि देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमः तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशो ब्राह्मणस्त्रिविदः विदस्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादृत प्रवर्तन्ते प्रवर्तो सत ब्रह्मवादीना तदितनभ्यसंधार फल य्रिया दानक्रियाश्च क्रिय मोक्ष कांक्षिभ सद्भावे साधुभावे च तदित्ये तत्प्रयुज्यते प्रशस्ते कर्मणि तथा सच्चब्द पार्थ युज्यते यज्ञे तपसि दाने च स्थिते सदिति चोच्यते कर्म चैव तदर्थीयम् सदित्ये वाभिधीयते अश्रद्धया हुतं तपस् तप्तंकृ तं चयत् असदित्यच्छते पार्थ नच नचत प्रेत्य नोहिह उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्री कृष्ण अर्जुन नाम सप्तदशो ॐ श्रीकृष्णार्पणमस्तु